श्रीमहालक्ष्मी अष्ट नमस्तेऽस्तु महामायी श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञ सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोऽस्तु ते आद्यन्ते रहिते देवि आद्यशक्ति महेश्वरी योगजय योगसम्भूते महालक्ष्मी नमो स्थूलसूक्ष्मे महारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासंस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नाणालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते महालक्ष्माष्टकस्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशणं महालक्ष्मीर्भवै नित्यं प्रसन्ना शुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवि महालक्ष्मी नमोऽस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोऽस्तु महा ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते – ते रहिते देवि आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महोदरे महो – महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासंस्थिते देवि परब्रह्मस्वरूपिणी परमेशे जगन्मातर महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नाणालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमो स्तुते महालक्ष्माष्टक स्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यम् प्राप्नोति सर्वदा एककाले पठे नित्यम् महापापविनाशनम् विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवै नित्यं प्रसन्ना शुभा नमस्ते स्तु महामायी श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे महालक्ष्मी नमोऽस्तु ते सर्वज्ञ सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्ते रहिते देवि आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महोदरे महो महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासंस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातर् महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नाणालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्माष्टकस्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यम् महापापविनाशणम् द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशणम् महालक्ष्मीर्भवै नित्यं प्रसन्ना वरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञ सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी भक्तिमुक्तिप्रदायिनी मन्त्रमोस्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्ते रहिते देवी आद्यशक्ति महेश्वरी योगजे योगजययोगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महोदरे महो महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासंस्थिते देवी परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नाणालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्मष्टकस्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशणं महालक्ष्मीर्भवै नित्यं प्रसन्ना वरदाशुभा नमस्ते स्तु महामायी श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमो आद्यन्ते रहिते देवि आद्यशक्ति महेश्वरि योगजय योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महोदरे महो महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासंस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातर महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नाणालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्माष्टकस्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशणम् महालक्ष्मीर्भवै नित्यं प्रसन्ना वरदाशुभा